सह नौ पुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्तिः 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 ॐ अम्भस्य पारे भुवनस्य मध्ये नागस्य पृष्ठे महतो महीयान् शुक्रेण ज्योतिगुंसि समनुप्रविष्टः प्रजापतिश्चरति गर्भे अन्तः यस्मिन्निदगुं सञ्च विचैति सर्वं यस्मिन्नेवा अधिविश्वे निषेदुः तदेव भूतं तदुभव्यमा इदं तदक्षरे परमे व्योमन् येनावृतं खञ्च दिवं महीं च येनादित्यस्तपति तेजसा भ्राजसा च यमन्तः समुद्रे कवयोपयन्ति यदक्षरे परमे प्रजाः यतः प्रसूता जगतः प्रसूतीतो येन जीवान्यचसर्ज भूम्याम् यदोषधीभिः पुरुषान् पशूगिश्च विवेशभूतानि चराचराणि अतः परन्नान्यदणीयसगुं हि परात्मरय्यन्महतो महान्तम् यदेकमव्यक्तमनन्तरूपं विश्वं पुराणन्तमसः परस्तात् तदेवर्तन्तदु सत्यमाहुस्तदेव ब्रह्म परमं कवीनाम् इष्टापूर्तं बहुधा जातं जायमानं विश्वं बिभर्ति भुवनस्य नाभिः तदेवाग्निस्तद्वायुस्तत्सूर्यस्तदु चन्द्रमाः तदेव शुक्रममृतं तद्ब्रह्म तदापः स प्रजापतिः सर्वे निमेषा जज्ञिरे विद्युतः पुरुषादधि कलामुहूर्ताः काष्ठाश्चाहोरात्राश्च सर्वशः अर्धमासा मासा ऋतवः संवत्सरश्च कल्पन्ताम् स आपः प्रदुःखे उभे इमे अन्तरिक्षमथो सुवः नैनमूर्ध्वन्न तिर्यञ्चन्न मध्ये परिजग्रभत न तस्येषे कश्चन तस्य नाम महद्यशः न सन्दृशे तिष्ठति रूपमस्य न चक्षुषा पश्यति कश्चनैनम् हृदा मनीषा मनसाभिक्लृप्तो य एनं विदुरमृतास्ते भवन्ति अध्यः सम्भूतो हिरण्यगर्भ इत्यष्टौ एष हि देवः प्रदिशो नु सर्वाः पूर्वो हि जातः स उगर्भे अन्तः स विजायमानः स जनिष्यमाणः प्रत्यङ्मुखास्तिष्ठति विश्वतो मुखः विश्वतश्चक्षुरुत विश्वतो मुखो विश्वतो हस्त उत विश्वतस्पात् संबाहुभ्यान्नमति सम्पतत्रैर्द्या वा पृथिवी जनयन् देव एकः वेनस्तत्पश्यन् विश्वा भुवनानि विद्वान् यत्र विश्वं भवत्येकनीलम् यस्मिन्निदगुं सञ्च विचैकगुं स ओतः प्रोतश्च विभुः प्रजासु
प्रतद्वोचे अमृतम् नु विद्वान् गन्धर्वो नाम निहितम् गुहासु त्रीणि पदानि हिता गुहासु यस्तद्वेद स विदुः पिता सत् स नो बन्धुर्जनिता स विधाता धामानि वेद भुवनानि विश्वा यत्र देवा अमृतमानशानास्तृतीये धामान्यभ्यैरयन्त परित्या वा पृथिवी यन्ति सद्यः परिलोकान् परिदिशः परिसुवः ऋतस्य तन्तुम् विततम् विचृत्य तदपश्यत्तदभवत् प्रजासु परीत्य लोकान् परीत्य भूतानि परीत्य सर्वाः प्रदिशो दिशश्च प्रजापतिः प्रथमजातस्यात्मनात्मानमभिसम्बभूव सदसस्पतिमद्भुतम् प्रियमिन्द्रस्य काम्यम् स निम्मेधामयाशिषम् उद्दीप्य स्वजातवेदोपघ्नन्निरृतिम् मम पशुगिश्च मह्यमावह जीवनम् च दिशो दिशा मानो हि गुंसीज्जातवेदो गामश्वम् पुरुषम् जगत् अबिभ्रदग्न आगहि श्रिया मा परिपातय पुरुषस्य विद्मसहस्राक्षस्य महादेवस्य धीमहि तन्नो रुद्रः प्रचोदयात् तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् तत्पुरुषाय विद्महे चक्रतुण्डाय धीमहि तन्नो नन्दिः प्रचोदयात् तत्पुरुषाय विद्महे महासेनाय धीमहि तन्नः षण्मुखः प्रचोदयात् तत्पुरुषाय विद्महे सुवर्णपक्षाय धीमहि तन्नो गरुडः प्रचोदयात् वेदात्मनाय विद्महे हिरण्यगर्भाय धीमहि तन्नो ब्रह्म प्रचोदयात् नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् वज्रनखाय विद्महे तीक्ष्णदग्गष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् भास्कराय विद्महे महद्युतिकराय धीमहि तन्नो आदित्यः प्रचोदयात् वैश्वानराय विद्महे लालीलाय धीमहि तन्नो अग्निः प्रचोदयात् कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गिः प्रचोदयात् सहस्रपरमा देवी शतमूला शताङ्कुरा सर्वगन्धरतु मे पापम् दूर्वादुःस्वप्ननाशनी काण्डात् प्ररोहन्ति परुषः परि एवानो दूर्वे प्रतनुसहस्रेण शतेन च या शतेन प्रतनोषि सहस्रेण विरोहसि तस्यास्ते देवीष्टके विधेम हविषा वयम्
अश्वक्रान्ते रथक्रान्ते विष्णुक्रान्ते वसुन्धरा शिरसा धारयिष्यामि रक्षस्व माम् पदे पदे भूमिर्धेनुर्धरणी लोकधारिणी उद्धृतासि वराहेण कृष्णेन शतबाहुना मृत्तिके हन मे पापै यन्मया दुष्कृतम् कृतम् मृत्तिके ब्रह्मदत्तासि काश्यपेनाभिमन्त्रिता मृत्तिके देहि मे पुष्टिम् त्वयि सर्वम् प्रतिष्ठितम् मृत्तिके प्रतिष्ठिते सर्वम् तन्मे निर्णुत मृत्तिके तया हतेन पापेन गच्छामि परमाम् गतिम् यत इन्द्रभयामहे ततो नो अभयम् कृधि मघवञ्छग्धितवतन्न ऊतये विद्विषो विमृदो जहि स्वस्तिदा विशस्पतिर्वृत्रः विमृदो वशी ऋषेन्द्रः पुर एतु न स्वस्तिदा अभयङ्करः स्वस्ति न इन्द्रो वृद्धश्रवा स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु आपान्तमन्युस्त्रिपलप्रभर्माथु निश्चिमी वाञ्छरुमागुम् व्रजीषी सोमो विश्वान्यतसा वदानि नारुवागिन्द्रम् प्रतिपानानि देभुः ब्रह्मजज्ञानम् प्रथमम् पुरस्ताद्विसीमतः सुरुचो वेन आवह स बुद्ध्रिया उपमा अस्य विष्ठाः सतश्च योनिमसतश्च विवः स्योना पृथिविभवा दृक्षरा निवेशनी यच्छा नः शर्म सप्रथाः गन्धद्वारान्दुराधर्षान्नित्यपुष्टाङ्गरीषिणीम् ईश्वरीगुम् सर्वभूतानाम् तामिहोपह्वये श्रियम् श्रीर्मे भजतु अलक्ष्मीर्मे नश्यतु विष्णुमुखा वै देवाश्छन्दोभिरिमाल्लोकाननपजय्यमभ्यजयन् महागुम् इन्द्रो वज्रबाहुः षोडशी शर्म यच्छतु स्वस्ति नो मघवा करोतु हन्तु पाप्मानय्योऽस्मान् द्वेष्टि सोमानग्स्वरणम् कृणु हि ब्रह्मणस्पते कक्षीवन्तय्य औषिजम् शरीरम् यज्ञशमलम् कुसीदन्तस्मिन् सीदतु योऽस्मान् द्वेष्टि चरणम् पवित्रम् विततम् पुराणम् येन पूतस्तरति दुष्कृतानि तेन पवित्रेण शुद्धेन पूता अधिपाप्मानमरातिन्तरेम सजोषा इन्द्रसगणो मरुद्भिः सोमम् पिबवृत्रहञ्छूरविद्वान् जहि शत्रूगुम्रपमृदो नु दस्वाथाभयम् कृणु हि विश्वतो नः सुमित्रा न आप ओषधयः सन्तु दुर्मित्रास्तस्मै भूयाश्रियोऽस्मान् द्वेष्टियम् च वयम् द्विष्मः आपोहिष्ठामयो भुवस्तान ऊर्जे दधातन महेरणाय चक्षसे यो वः शिवतमो रसस्तस्य भाजयते हनः उशतीरिव मातरः तस्मा अरङ्गमामभोजस्य क्षयाय जिन्मथ
आपो जनयथा च नः हिरण्यशृङ्गम् वरुणम् प्रपद्ये तीर्थम् मे देहि याचितः यन्मया भुक्तमसाधूनाम् पापेभ्यश्च प्रतिग्रहः यन्मे मनसा वाचा कर्मणा वा दुष्कृतम् कृतम् तन्न इन्द्रो वरुणो बृहस्पतिः सविता च पुनन्तु पुनः पुनः नमोऽग्नये सुमते नम इन्द्राय नमो वरुणाय नमो वारुण्यै नमोऽभ्यः यदपाङ्क्रूरै यदमेच्छै यदशान्तम् तदपगच्छतात् अत्याशनादतीवानाद्यच्च उग्रात् प्रतिग्रहात् तन्नो वरुणो राजा पाणिना ह्यवमर्शतु सोऽहमपापो विरजो निर्मुक्तो मुक्तकिल्बिषः नागस्य पृष्ठमारुह्य गच्छेत् ब्रह्मसलोकताम् यश्चाप्सु वरुणः स पुनात्वघमर्षणः इमं मे गङ्गे यमुने सरस्वतिषु तुद्रिस्तोमगुंस च तापरुष्णिजा असि क्निजामरुद्वृधे वितस्तजार्जीकीये शृणुह्यासु शोमया ऋतम् च सत्यम् चाभीर्थात्तपसोऽध्यजायत ततो रात्रिरजायत ततः समुद्रो अर्णवः समुद्रादर्णवादधि संवत्सरो अजायत अहोरात्राणि विदधद्विश्वस्य मिषतो वशी सूर्या चन्द्रमसौ धाता यथा पूर्वमकल्पयत् दिवम् च पृथिवीम् चान्तरिक्षमथो सुवः यत्पृथिव्यागम् व्रजस्वमान्तरिक्षे विरोदसी इमागस्तदापो वरुणः पुनात्वघमर्षणः पुनन्तु वसवः पुनातु वरुणः पुनात्वघमर्षणः एष भूतस्य मध्ये भुवनस्य गोप्ता एष पुण्यकृतान् लोकानेष मृत्योर्हिरण्मयम् द्यावा पृथिव्योर्हिरण्मयगुं सर्गश्रितगुं सुवः स नः सुवः सगुं शिशाथि आर्द्रम् ज्वलति ज्योतिरहमस्मि ज्योतिर्ज्वलति ब्रह्माहमस्मि योऽहमस्मि ब्रह्माहमस्मि अहमस्मि ब्रह्माहमस्मि अहमेवाहन्माञ्जुहोमि स्वाहा अकार्यकार्यवकीर्णेस्तेन भ्रूणः गुरुतल्पगः वरुणो वामघमर्षणस्तस्मात् पापात् प्रमुच्यते रजो भूमिस्त्वमागुम् रोदयस्व प्रवदन्ति धीराः आक्रान् समुद्रः प्रथमे विधर्मम् जनयन् प्रजाभुवनस्य राजा वृषा पवित्रे अधिसानो अव्ये बृहत्सोमो वावृधे सुभान इन्दुः जातवेदसे सुनवामसो ममराति यतो निदहाति वेदः स नः पर्षदति दुर्गाणि विश्वानावेव सिन्धुम् दुरितात्यग्निः तामग्निवर्णान् तपसा ज्वलन्तीम् वैरोचनीम् कर्मफलेषु जुष्टाम्
दुर्गाम् देवीगुम् शरणमहम् प्रपद्ये सुतरसि तरसे नमः अग्ने त्वम् पारयानव्यो अस्मान् स्वस्तिभिरति दुर्गाणि विश्वा ओश्च पृथ्वी बहुलान भ्रुवी भवतो कायतनयाय शंयोः विश्वानि नो दुर्गः जातवेदः सिन्धुन्ननावादुरितातिपर्षे अग्ने अत्रिवन्मनसा गृणानोऽस्माकम् बोध्यवितातनूनाम् प्रतनाजितगुम् सहमानमुग्रमग्निगुम् हुवेम परमात्सधस्थात् स नः पर्षदति दुर्गाणि विश्वाक्षामद्देवो अतिदुरितात्यग्निः प्रत्नोषिकमेड्यो अध्वरेषु सनाच्च होतानव्यश्च सत्सि स्वाञ्चाग्ने तनुवम् विप्रयस्वास्मभ्यम् च सौभगमायजस्व गोभिर्जुष्टमयुजो निषिक्तम् तवेन्द्रविष्णोरनुसञ्चरेम नाकस्य पृष्ठमभिसंवसानो वैष्णवीम् लोक इह मादयन्ताम् भूरन्नमग्नये पृथिव्यै स्वाहा भुवोन्नम् वायवेऽन्तरिक्षाय स्वाहा सुवरन्नमादित्याय दिवे स्वाहा भूर्भुवः सुवरन्नम् चन्द्रमसे दिग्भ्यः स्वाहा नमो देवेभ्यः स्वधा पितृभ्यो भूर्भुवः सुवरन्नमो भूरग्नये पृथिव्यै स्वाहा भुवो वायवेऽन्तरिक्षाय स्वाहा सुवरादित्याय दिवे स्वाहा भूर्भुवः सुवश्चन्द्रमसे दिग्भ्यः स्वाहा नमो देवेभ्यः स्वधा पितृभ्यो भूर्भुवः सुवरग्न ॐ भूरग्नये च पृथिव्यै च महते च स्वाहा भुवो वायवे चान्तरिक्षाय च महते च स्वाहा सुवरादित्याय च दिवे च महते च स्वाहा भूर्भुवः सुवश्चन्द्रमसे च नक्षत्रेभ्यश्च दिग्भ्यश्च महते च स्वाहा नमो देवेभ्यः स्वधा पितृभ्यो भूर्भुवः सुवर्महरो पाहि नो अग्न एनसे स्वाहा पाहि नो विश्ववेदसे स्वाहा यज्ञम् पाहि विभावसो स्वाहा सर्वम् पाहि शतक्रतो स्वाहा पाहि नो अग्न एकया पाह्युतद्वितीयया पाह्योर्जम् तृतीयया पाहि गेभ्यश्च तसृभिर्वसो स्वाहा यश्छन्दसा वृषभो विश्वरूपश्छन्दोऽभ्यश्छन्दागस्याविवेश स चागुंशिक्यः पुरोवाचोपनिषदिन्द्रो ज्येष्ठ इन्द्रियाय ऋषिभ्यो नमो देवेभ्यः स्वधा पितृभ्यो भूर्भुवः सुवश्छन्द ॐ नमो ब्रह्मणे धारणम् मे अस्त्वनिराकरणम् धारयिता भूया सङ्कर्णयोः श्रुतम् माच्योढ्वम् ममामुष्य ॐ ऋतम् तपः सत्यम् तपः श्रुतम् तपः शान्तम् तपोदमस्तपः शमस्तपो दानम् तपो यज्ञम् तपो भूर्भुवः सुवर्ब्रह्मैतदुपास्यैतत्तपः यथा वृक्षस्य सम्पुष्पितस्य दूरात् गन्धो वात्येवम् पुण्य
यस्य कर्मणो दूराद्गन्धो वाति यथासि धारां कर्ते वहितामवक्रामे युवे युवे हवा विह्वयिष्यामि कर्तं पतिष्यामीत्येवममृतादात्मानं जुगुप्सेत् अणोरणीयान् महतो महीयानात्मा गुहायान्निहितोऽस्य जन्तोः तमक्रतुं पश्यति वीतशोको धातुः प्रसादान्महिमानमीशम् सप्त प्राणाः प्रभवन्ति तस्मात् सप्तार्चिषः समिधः सप्त जिह्वाः सप्त इमे लोकायेषु चरन्ति प्राणा गुहाशयान्निहिताः सप्त सप्त अतः समुद्रा गिरयश्च सर्वेऽस्माच्छ्यन्दन्ते सिन्धवः सर्वरूपाः अतश्च विश्वा ओषधयो रसाच्च येनैष भूतस्तिष्ठत्यन्तरात्मा ब्रह्मा देवानां पदवीः कवीनां ऋषिर्विप्राणां महिषो मृगाणाम् शेनो गृध्राणागस्वतिरुवना नागुं सोमः पवित्रमत्येतिरेभन् अजामेकाल्लोहितशुक्लकृष्णां बह्वीं प्रजां जनयन्ती गुंसरूपाम् अजो ह्येको जुषमाणो नुषे तेजः आत्येनां भुक्तभोगामजोऽन्यः हगुंसशुचिषद्वसुरन्तरिक्षसद्धोता वेदिशदतिथिर्दुरोणसत् ऋषद्वरसदृतसज्जो असदब्जा गोजारतजा अद्रिजारतं बृहत् घृतं मिमिक्षिरे घृतमस्सृजो निर्घृते श्रितो घृतमवस्य धामा अनुश्वतमावहमादयस्व स्वाहा कृतं वृषभवक्षिहव्यम् समुद्रादूर्मिर्मधुमागुम् उदारदुपागुं शुना सममृतत्वमानट् घृतस्य नाम गुह्यं यदस्ति जिह्वा देवानाममृतस्य नाभिः वयं नाम प्रब्रवामा घृतेनास्मिन् यज्ञे धारयामा नमोभिः उपब्रह्मा शृणवच्छस्य मानं चतुःशृङ्गो वमीर्गौर एतत् चत्वारि शृङ्गात्रयो अस्य पादा द्वे शीर्षे सप्तहस्तासो अस्य त्रिधा बद्धो वृषभोरोरवीति महो देवो मर्त्यागुम् आविवेश त्रिधा हितं पणिभिर्गुह्यमानङ्गविदेवासो घृतमन्वविन्दन् इन्द्र एकगुं सूर्य एकं जजानवेनादेकग्स्वधया निष्टतक्षुः यो देवानां प्रथमं पुरस्ताद्विश्वाधियो रुद्रो महर्षिः हिरण्यगर्भं पश्यत जायमानगुं स नो देवः शुभया स्मृत्या संयुनक्तु यस्मात्परन्नापरमस्ति किञ्चिद्यस्मान्नाणीयो न ज्यायोऽस्ति कश्चित् वृक्ष इव स्तब्धो दिवि तिष्ठत्येकस्तेनेदं पूर्णं पुरुषेण सर्वम् न कर्मणा न प्रजया धनेन त्यागेनैके अमृतत्वमानशुः परेण नाकन्निहितं गुहायां विभ्राजते तद्यतयो विशन्ति
वेदान्तविज्ञानसुनिश्चितार्थाः सन्न्यासयोगाद्यतयः शुद्धसत्त्वाः ते ब्रह्मलोके तु परान्तकाले परामृतात् परिमुच्यन्ति सर्वे बह्रम् विपापम् परमेष्मभूतै यत्पुण्डरीकम् पुरमध्यसर्गस्थम् तत्रापि दह्रम् गगनम् विशोकस्तस्मिन् यदन्तस्तदुपासितव्यम् यो वेदादौ स्वरः प्रोक्तो वेदान्ते च प्रतिष्ठितः तस्य प्रकृतिलीनस्य यः परः स महेश्वरः सहस्रशीर्षम् देवम् विश्वाक्षम् विश्वशम्भुवम् विश्वम् नारायणम् देवमक्षरम् परमम् पदम् विश्वतः परमान्नित्यम् विश्वम् नारायणगम् हरिम् विश्वमेवेतुम् पुरुषस्तद्विश्वमुपजीवति पतिम् विश्वस्यात्मेश्वरगुम् शाश्वतगुम् शिवमच्युतम् नारायणम् महाज्ञेयम् विश्वात्मानम् परायणम् नारायणपरो ज्योतिरात्मा नारायणः परः नारायणपरम् ब्रह्म तत्त्वम् नारायणः परः नारायणपरो ध्याताध्यानम् नारायणः परः यच्च किञ्चिज्जगत् सर्वम् दृश्यते श्रूयतेऽपि वा बहिश्च तत्सर्वम् व्याप्य नारायणस्थितः अनन्तमव्ययम् कविगुम् समुद्रेऽन्तम् विश्वशम्भुवम् पद्मकोशप्रतीकाशगुम् हृदयम् चाप्यथो मुखम् अधो निष्ट्यावितस्यान्तेनाभ्यामुपरि तिष्ठति ज्वालमालाकुलम् भाति विश्वस्यायतनम् महत् सन्ततगुम् शिलाभिस्तुलम् भत्याकोशसन्निभम् तस्यान्ते सुशिरगुम् सूक्ष्मम् तस्मिन् सर्वम् प्रतिष्ठितम् तस्य मध्ये महानग्निर्विश्वार्चिर्विश्वतो मुखः सोऽग्रभुग्विभजन् तिष्ठन्नाहारमजरः कविः द्रियगोर्ध्वमधः शायीरश्मयस्तस्य सन्तता सन्तापयति स्वम् देहमापादतलमस्तकः तस्य मध्ये वह्निशिखा अणीयोर्ध्वा व्यवस्थितः नीलतो यदमध्यस्थाद्विद्युल्लेखे वभास्वरा नीवारशोकवत्तन्वी पीताभास्वत्यणुपमा तस्या शिखाया मध्ये परमा आत्मा व्यवस्थितः स ब्रह्म शिवः स हरिः सेन्द्रः सोऽक्षरः परमस्वराट् आदित्यो वा एष एतन्मण्डलम् तपति तत्र तारचस्तदृचा मण्डलगुम् सर्चाल्लोकोऽथय एष एतस्मिन्मण्डलेऽर्च्यर्दीप्यते तानि सामानि ससाम्नाल्लोकोऽथय एष एतस्मिन्मण्डलेऽर्चिषि पुरुषस्तानि यजोगुंषि स यजुषा मण्डलगुम् स यजुषाल्लोकः सैषात्रय्येव विद्यातपतिज एषोऽन्तरादित्ये हिरण्मयः पुरुषः आदित्य
सत्यो वै तेज ओजो बलै यशश्चक्षुश्रोत्रमात्मा मनो मन्युर्मनुर्मृत्युः सत्योमित्रो वायुराकाशः प्राणो लोकपालः कः किङ्कन्तत्सत्यमन्नममृतो जीवो विश्वः कतमः स्वयम्भुब्रह्मैतदमृत एष पुरुष एष भूतानामधिपतिर्ब्रह्मणः सायुज्यगुं स लोकतामाप्नोत्येतासामेव देवतानागुं सायुज्यगुं सार्ष्टितागुं समानलोकतामाप्नोति य एवं वेदेत्युपनिषत् निधनपतये नमः निधनपतान्तिकाय नमः ऊर्ध्वाय नमः ऊर्ध्वलिङ्गाय नमः हिरण्याय नमः हिरण्यलिङ्गाय नमः सुवर्णाय नमः सुवर्णलिङ्गाय नमः दिव्याय नमः दिव्यलिङ्गाय नमः भवाय नमः भवलिङ्गाय नमः शरूवाय नमः शरूवलिङ्गाय नमः शिवाय नमः शिवलिङ्गाय नमः ज्वलाय नमः ज्वललिङ्गाय नमः आत्माय नमः आत्मलिङ्गाय नमः परमाय नमः परमलिङ्गाय नमः एतत्सोमस्य सूर्यस्य सर्वलिङ्गस्थापयति पाणिमन्त्रम् पवित्रम् सद्यो जातम् प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनाति भवे भवस्व माम् भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमथनाय सर्वभूतदमनाय नमो मनोन्मनाय नमः घोरेभ्योऽथ घोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वशर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणाधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो नमो हिरण्यबाहवे हिरण्यवर्णाय हिरण्यरूपाय हिरण्यपतयेऽम्बिकापतय उमापतये पशुपतये नमो नमः ऋतगुं सत्यं परं ब्रह्म पुरुषं कृष्णपिङ्गलम् ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमो नमः सर्वो वै रुद्रस्तस्मै रुद्राय नमो अस्तु पुरुषो वै रुद्रः सन्महो नमो नमः विश्वं भूतं भुवनं चित्रं बहुधा जातं जायमानं च यत् सर्वो ह्येष रुद्रस्तस्मै रुद्राय नमो अस्तु कद्रुद्राय प्रचेतसे मेढुष्टमाजतव्यसे वोचे मशन्तमगुं हृदे सर्वो ह्येष रुद्रस्तस्मै रुद्राय नमो अस्तु यस्य वै कङ्कत्यग्निहोत्रहवणी भवति प्रत्येवास्याहुतयस्तिष्ठन्त्यथो प्रतिष्ठित्यै कृणुष्व पाच इति पञ्च
अदितिर्देवा गन्धर्वा मनुष्याः पितरोऽसुरास्तेषां सर्वभूतानां माता वेदिनी मही सावित्री गायत्री जगद्रूपी पृथ्वी बहुला विश्वभूता कतमा काया सा सत्येत्यमृतेति वसिष्ठा आपो वा इदगुं सर्वं विश्वभूतान्यापः प्राणा वा आपः पशव आपोऽन्नमापोऽमृतमापः सम्राडापो विराडापः स्वराडापश्छन्दागस्यापो ज्योतिगस्यापो यजुगस्यापः सत्यमापः सर्वा देवता आपो भूर्भुवः सुवराप ॐ आपः पुनन्तु पृथिवीं पृथिवी पूता पुनातु माम् पुनन्तु ब्रह्मणस्पतिर्ब्रह्म पूता पुनातु माम् यदुच्छिष्टमभोज्यै यद्वा दुश्चरितं मम सर्वं पुनन्तु मामापो सताञ्च प्रतिग्रहग स्वाहा अग्निश्च मामन्युश्च मन्युपतयश्च मन्युकृतेभ्यः पापेभ्यो रक्षन्ताम् यदन्धा पापमकार्षम् मनसा वाचा हस्ताभ्याम् पद्भ्यामुदरेण शिष्णा अहस्तदवलुम्पतु यत्किञ्च दुरितं मयि इदमहं माममृतयोनौ सत्ये ज्योतिषि जुहोमि स्वाहा सूर्यश्च मामन्युश्च मन्युपतयश्च मन्युकृतेभ्यः पापेभ्यो रक्षन्ताम् यद्रात्र्या पापमकार्षम् मनसा वाचा हस्ताभ्याम् पद्भ्यामुदरेण शिष्णा रात्रिस्तदवलुम्पतु यत्किञ्च दुरितं मयि इदमहं माममृतयोनौ सूर्ये ज्योतिषि जुहोमि स्वाहा ओमित्येकाक्षरं ब्रह्म अग्निर्देवता ब्रह्म इत्यार्षम् गायत्रम् छन्दं परमात्मं स्वरूपम् सायुज्यं विनियोगम् आयातु वरदा देवी अक्षरं ब्रह्म संहितम् गायत्रीं छन्दसां मातेदं ब्रह्म जुषस्व मे यदह्नात् कुरुते पापं तदह्नात् प्रतिमुच्यते यद्रात्र्यात् कुरुते पापं तद्रात्र्यात् प्रतिमुच्यते सर्ववर्णे महादेवी सन्ध्या विद्ये सरस्वती ओजोऽसि सहोऽसि बलमसि भ्राजोऽसि देवानान्धामनामासि विश्वमसि विश्वाजुः सर्वमसि सर्वायुरभिभूरों गायत्रीमावाहयामि सावित्रीमावाहयामि सरस्वतीमावाहयामि छन्दर्षीमावाहयामि श्रियमावाहयामि गायत्र्या गायत्री छन्दो विश्वामित्र ऋषिः सविता देवताग्निर्मुखं ब्रह्मा शिरो विष्णुर्हृदयगुं रुद्रशिखा पृथिवी योनिः प्राणापानव्यानो दानसमाना सप्राणा श्वेतवर्णा साङ्ख्यायन सगोत्रा गायत्री चतुर्विंशत्यक्षरा त्रिपदा षट्कुक्षिः पञ्चशीर्षोपनयने विनियोग ॐ भूः ॐ भुवः ॐ सुवः ॐ महः ॐ जनः ॐ तपः ॐ सत्यम् ॐ तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि
धियो यो नः प्रचोदयात् ओमापो ज्योतिरसोऽमृतम् ब्रह्म भूर्भुवः सुवरो उत्तमे शिखरे जाते भूम्याम् पर्वतमूर्धनि ब्राह्मणेभ्योऽभ्यनुज्ञाता गच्छ देवि यथा सुखम् स्तुतो मया वरदा वेदमाता प्रचोदयन्ती पवने द्विजाता आयुः पृथिव्याम् द्रविणम् ब्रह्मवर्चसम् मह्यम् दत्त्वा प्रजातुम् ब्रह्मलोकम् घृणिः सूर्य आदित्यो न प्रभावात्यक्षरम् मधुक्षरन्ति तद्रसम् सत्यम् वै तद्रसमापो ज्योतिरसोऽमृतम् ब्रह्म भूर्भुवः सुवरो ब्रह्ममेतु माम् मधुमेतु माम् ब्रह्ममेव मधुमेतु माम् यास्ते सोम प्रजावत्सोऽभिसो अहम् दुष्वप्नहन्दुरुष्यः यास्ते सोम प्राणागस्ताञ्जुहोमि त्रिसुपर्णमयाचितम् ब्राह्मणाय दद्यात् ब्रह्महत्याम् वा एते घ्नन्ति ये ब्राह्मणास्त्रिसुपर्णम् पठन्ति ते सोमम् प्राप्नुवन्ति आसहस्रात् पङ्क्तिम् पुनन्ति ॐ ब्रह्ममेधया मधुमेधया ब्रह्ममेव मधुमेधया अद्यानो देवसवितः प्रजावत्साभिः सौभगम् परा दुष्वप्निजगुंसुवा विश्वानि देवसवितर्दुरितानि परासुवा यद्भद्रम् तन्म आसुवा मधुवातारतायते मधुक्षरन्ति सिन्धवः माद्वेर्नः सन्तोषधीः मधुनक्तमुतोषसि मधुमत्पार्थिवगुम् रजः मधुद्यौरस्तु नः पिता मधुमान्नो वनस्पतिर्मधुमागुम् अस्तु सूर्यः माध्वेर्गावो भवन्तु नः य इमम् त्रिसुपर्णमयाचितम् ब्राह्मणाय दद्यात् भ्रूणहत्याम् वा एते घ्नन्ति ये ब्राह्मणास्त्रिसुपर्णम् पठन्ति ते सोमम् प्राप्नुवन्ति आसहस्रात् पङ्क्तिम् पुनन्ति ॐ ब्रह्ममेधवा मधुमेधवा ब्रह्ममेव मधुमेधवा ब्रह्मादेवानाम् पदवीः कवीनामृषिर्विप्राणाम् महिषो मृगाणाम् श्येनो गृध्राणागस्वधितिरुवनानागुम् सोमः पवित्रमत्येतिरेभन् अगुंसः शुचिषद्वसुरन्तरिक्षसद्धोता वेदिशदतिथिर्दुरोणसत् वृषद्वरसदृतसद्व्योमसदब्जा गोजारुतजा अद्रिजारुतम् बृहत् रुचेत्वा समित्स्रवन्ति सरितो नथेनाः अन्तर्हृता मनसा पूयमानाः घृतस्य धारा अभिजाकशीमि हिरण्ययो वेतसो मध्य आसाम् तस्मिन् सुवर्णो मधुकृत्कुलायै भजन्नास्ते मधुदेवताभ्यः तस्यासते हरयः सप्ततीरे स्वधान्दुहाना अमृतस्य धाराम्
य इदम् त्रिसुपर्णमयाचितम् ब्राह्मणाय दद्यात् वीरहत्याम् वा एते घ्नन्ति ये ब्राह्मणास्त्रिसुपर्णम् पठन्ति ते सोमम् प्राप्नुवन्ति आसहस्रात् पङ्क्तिम् पुनन्ति ॐ मेधा देवी जुषमाणा न आगाद्विश्वाची भद्रा सुमनस्यमाना त्वया जुष्टानुगमाना दुरुक्तान् बृहद्वदेम विदथे सुवीराः त्वया जुष्टऋषिर्भवति देवि त्वया ब्रह्मागतश्रीरुतत्वया त्वया जुष्टश्चित्रम् विन्दते वसुसानो जुषस्वद्रविणो न मेधे मेधाम् इन्द्रो ददातु मेधाम् देवी सरस्वती मेधाम् मे अश्विना बुभावा दत्ताम् पुष्करस्रजा अप्सरासु च या मेधा गन्धर्वेषु च यन्मनः दैवीम् मेधा सरस्वती सा माम् मेधासुरभिर्जुषतागस्वाहा आमाम् मेधासुरभिर्विश्वरूपा हिरण्यवर्णा जगती जगम्या ऊर्जस्वती पयसा पिन्वमाना सा माम् मेधासु प्रतीकाजुषन्ताम् मयि मेधाम् मयि प्रजाम् मयि अग्निस्तेजो दधातु मयि मेधाम् मयि प्रजाम् मयीन्द्र इन्द्रियम् दधातु मयि मेधाम् मयि प्रजाम् मयि सूर्यो भ्राजो दधातु अपैतु मृत्युरमृतम् न आगन्वैव स्वतो नो अभयम् कृणोतु पर्णम् वनस्पतेरिवाभिनश्यीयतागम् रजिः सचतान्नश्यचीपतिः परम् मृत्यो अनुपरेहि पन्थायस्ते स्व इतरो देवयानात् चक्षुष्मते शृण्वते ते ब्रवीमिमानः प्रजागुम् रीरिषो मोदवीरान् वातम् प्राणम् मनसान्वारभामहे प्रजापतीयो भुवनस्य गोपाः स न मृत्योस्त्रायताम् पात्वगुंहसोज्योज्जीवा जरामशीमहि अमुत्रभूयादथ यद्यमस्य बृहस्पते अभिशस्ते रमुञ्चः प्रत्योहतामश्विना मृत्युमस्माद्देवानामग्नेभिषजाशचीभिः हरितुम् हरन्तमनुयन्ति देवा विश्वस्येशानम् वृषभम् मतीनाम् ब्रह्मस्वरूपमनुमेदमागादयनम् वा विवधेर्विक्रमस्व शङ्कैरग्निमिन्धान उभौ लोकौ सनेमहम् उभयोर्लोकयोररुद्धाति मृत्युन्तराम्यहम् माचिदो मृत्यो मावधीर्मा मे बलम् विवृहो मा प्रमोषीः प्रजाम् मा मे रीरिष आयुरुग्रनृचक्षसन्त्वा हविषा विधेम मान महान्तमुतमान अर्धगम् मान उक्षन्तमुतमान उक्षितम् मानो वधेः पितरम् मातमातरम् प्रियामानस्तनुवो रुद्ररीरिषः मानस्तोकेतनये मान आयुषि मानो गोषु मानो अश्वेषु रीरिषः वीरान्मानो रुद्रभामितो वधीर्हविष्मन्तो नमसा विधेमते प्रजापतेन त्वदेतान्यन्यो विश्वा जातानि परिता बभूव यत्कामास्ते जुहुमस्तन्नो अस्तु वयज्ञस्यामपतयो वरीणाम् स्वस्तिदा विशस्पतिर्वृत्रः विमृधो वशी
वृषेन्द्रः पुर एतु न स्वस्तिता अभयङ्करः त्र्यम्बकं यजामहे सुगन्धिम् पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् ये ते सहस्रमयुतम् पाशा मृत्योमर्त्याय हन्तवे तान् यज्ञस्य मायजा सर्वानवयजामहे मृत्यवे स्वाहा मृत्यवे स्वाहा देवकृतस्यै न वयजनमसि स्वाहा मनुष्यकृतस्यै न वयजनमसि स्वाहा पितृकृतस्यै न वयजनमसि स्वाहा आत्मकृतस्यै न वयजनमसि स्वाहा अन्यकृतस्यै न वयजनमसि स्वाहा अस्मत्कृतस्यै न वयजनमसि स्वाहा यद्दिवाचनक्तम् चैनश्च कृमतस्या वयजनमसि स्वाहा यत्स्वपन्तश्च जाग्रतश्चैनश्च कृमतस्या वयजनमसि स्वाहा यत्सुषुप्तश्च जाग्रतश्चैनश्च कृमतस्या वयजनमसि स्वाहा यद्विद्वागुंसश्चाविद्वागुंसश्चैनश्च कृमतस्या वयजनमसि स्वाहा येन स वयजनमसि स्वाहा यद्वो देवाश्च कृमजिह्वया गुरुमनसो वा प्रयुति देवहेडनम् अरावायो न अभिदुच्छुनायते तस्मिन् तदेनो वसवो निधेतनः स्वाहा कामोकार्षेन्नमो नमः कामोकार्षेत् कामः करोति नाहं करोमि कामः कर्ता नाहं कर्ता कामः कारयिता नाहं कारयिता कामकामाय स्वाहा मन्युरकार्षेन्नमो नमः मन्युरकार्षेन्मन्युः करोति नाहं करोमि मन्युः कर्ता नाहं कर्ता मन्युः कारयिता नाहं कारयिता एष ते मन्यो मन्यवे स्वाहा तिलाञ्जुहोमि सरसा गुंसपिष्टान् गन्धारमम चित्ते रमन्तु स्वाहा गावो हिरण्यन्धनमन्नपानगुं सर्वेशागश्रियै स्वाहा श्रियं च लक्ष्मीं च पुष्टिं च कीर्तिं च धृण्यताम् ब्रह्मण्यं बहुपुत्रताम् श्रद्धामेधे प्रजाः सन्ददातु स्वाहा तिलाः कृष्णास्तिलाः श्वेतास्तिलाः सौम्यावशानुगाः तिलाः पुनन्तु मे पापं यत्किञ्चिद्दुरितं मयि स्वाहा चोरस्यान्नवश्राद्धं ब्रह्मः गुरुतल्पगः गोस्तेयगुं सुरापानं भ्रूणहत्यातिलाशान्तिगुं शमयन्तु स्वाहा श्रीश्च लक्ष्मीश्च पुष्टिश्च कीर्तिं च धृण्यताम् ब्रह्मण्यम् बहुपुत्रताम् श्रद्धामेधे प्रज्ञातु जातवेदः सन्ददातु स्वाहा प्राणापानव्यानोदानसमानामे शुद्ध्यन्तान् ज्योतिरहं विरजामि पाप्मा भूयासग् स्वाहा वाङ्मनश्चक्षुश्रोत्रजिह्वाघ्राणरेतो बुद्ध्याकोतिः सङ्कल्पा मे शुद्ध्यन्तान् ज्योतिरहं विरजामि पाप्मा भूयासग् स्वाहा त्वक्चर्ममाकुंसरुधिरमेधो मज्जास्नायवोऽस्थीनि मे शुद्ध्यन्तान् ज्योतिरहं विरजामि पाप्मा भूयासग् स्वाहा
शिरः पाणिपादपार्श्वपृष्ठोरोदरजङ्घशिष्णोपस्थपायवो मे शुध्यन्ताम् ज्योतिरहम् विरजाविपाप्मा भूयासङ्गस्वाहा उत्तिष्ठ पुरुष हरितपिङ्गललोहिताक्षि देहि देहि तदापयिता मे शुध्यन्ताम् ज्योतिरहम् विरजाविपाप्मा भूयासङ्गस्वाहा पृथिव्यापस्तेजो वायुराकाशा मे शुध्यन्ताम् ज्योतिरहम् विरजाविपाप्मा भूयासङ्गस्वाहा शब्दस्पर्शरूपरसगन्धा मे शुध्यन्ताम् ज्योतिरहम् विरजाविपाप्मा भूयासङ्गस्वाहा मनोवाक्कायकर्माणि मे शुध्यन्ताम् ज्योतिरहम् विरजाविपाप्मा भूयासङ्गस्वाहा अव्यक्तभावैरहङ्कारैर्ज्योतिरहम् विरजाविपाप्मा भूयासङ्गस्वाहा आत्मा मे शुध्यन्ताम् ज्योतिरहम् विरजाविपाप्मा भूयासङ्गस्वाहा अन्तरात्मा मे शुध्यन्ताम् ज्योतिरहम् विरजाविपाप्मा भूयासङ्गस्वाहा परमात्मा मे शुद्धन्ताम् ज्योतिरहम् विरजाविपाप्मा भूयासङ्गस्वाहा शुधे स्वाहा क्षुत्पिपासाय स्वाहा विविट्यै स्वाहा ऋग्विधानाय स्वाहा कशोत्काय स्वाहा क्षुत्पिपासामलम् ज्येष्ठामलक्ष्मीर्नाशयाम्यहम् अभूतिमसमृद्धिम् च सर्वान्निर्णुत मे पाप्मानग् स्वाहा अन्नमय प्राणमय मनोमय विज्ञानमयमानन्दमयमात्मा मे शुद्धन्ताम् ज्योतिरहम् विरजाविपाप्मा भूयासङ्गस्वाहा अग्नये स्वाहा विश्वेभ्यो देवेभ्यः स्वाहा ध्रुवाय भौमाय स्वाहा ध्रुवक्षितये स्वाहा अच्युतक्षितये स्वाहा अग्नये स्विष्टकृते स्वाहा धर्माय स्वाहा अधर्माय स्वाहा अद्भ्यः स्वाहा ओषधिवनस्पतिभ्यः स्वाहा रक्षो देवजनेभ्यः स्वाहा गृह्याभ्यः स्वाहा अवसानेभ्यः स्वाहा अवसानपतिभ्यः स्वाहा सर्वभूतेभ्यः स्वाहा कामाय स्वाहा अन्तरिक्षाय स्वाहा यदेजति जगति यच्च चेष्टति नाम्नो भागो यन्नाम्ने स्वाहा पृथिव्यै स्वाहा अन्तरिक्षाय स्वाहा दिवे स्वाहा सूर्याय स्वाहा चन्द्रमसे स्वाहा नक्षत्रेभ्यः स्वाहा इन्द्राय स्वाहा बृहस्पतये स्वाहा प्रजापतये स्वाहा ब्रह्मणे स्वाहा स्वधा पितृभ्यः स्वाहा नमो रुद्राय पशुपतये स्वाहा देवेभ्यः स्वाहा पितृभ्यः स्वधास्तु भूतेभ्यो नमः मनुष्येभ्यो हन्ता प्रजापतये स्वाहा परमेष्ठिने स्वाहा यथा कूपश्यतधारः सहस्रधारो अक्षितः
एवामे अस्तु धान्यगुं सहस्रधारमक्षितम् धनधान्यै स्वाहा ये भूताः प्रचरन्ति दिवानक्तम् बलिमिच्छन्दो विदुदस्य प्रेष्याः तेभ्यो बलिम् पुष्टिकामो हरामि मयि पुष्टिम् पुष्टिपतिर्दधातु स्वाहा ॐ तद्ब्रह्मा ॐ तद्वायुः ॐ तदात्मा ॐ तत्सत्यम् ॐ तत्सर्वम् ॐ तत्पुरोर्नमः अन्तश्चरति भूतेषु गुहायाम् विश्वमूर्तिषु त्वयि यज्ञस्त्वम् वषट्कारस्त्वमिन्द्रस्त्वगुम् रुद्रस्त्वम् विष्णुस्त्वम् ब्रह्मस्त्वम् प्रजापतिः त्वम् तदाप आपो ज्योतिरसोऽमृतम् ब्रह्म भूर्भुवः सुवरो श्रद्धायाम् प्राणे निविष्टो मृतम् जुहोमि श्रद्धायामपाने निविष्टो मृतम् जुहोमि श्रद्धायाम् व्याने निविष्टो मृतम् जुहोमि श्रद्धायामुदाने निविष्टो मृतम् जुहोमि श्रद्धायागुम् समाने निविष्टो मृतम् जुहोमि ब्रह्मणि व आत्मामृतत्वाय अमृतोपस्तरणमसि श्रद्धायाम् प्राणे निविष्टो मृतम् जुहोमि शिवो माभिषाप्रदाहाय प्राणाय स्वाहा श्रद्धायामपाने निविष्टो मृतम् जुहोमि शिवो माभिषाप्रदाहाय अपानाय स्वाहा श्रद्धायाम् व्याने निविष्टो मृतम् जुहोमि शिवो माभिषाप्रदाहाय व्यानाय स्वाहा श्रद्धायामुदाने निविष्टो मृतम् जुहोमि शिवो माभिषाप्रदाहाय उदानाय स्वाहा श्रद्धायागुम् समाने निविष्टो मृतम् जुहोमि शिवो माभिषाप्रदाहाय समानाय स्वाहा ब्रह्मणि व आत्मामृतत्वाय अमृतापिधानमसि श्रद्धायाम् प्राणे निविश्यामृतगुम् हुतम् प्राणमन्नेनाप्यायस्व श्रद्धायामपाने निविश्यामृतगुम् हुतम् अपानमन्नेनाप्यायस्व श्रद्धायाम् व्याने निविश्यामृतगुम् हुतम् व्यानमन्नेनाप्यायस्व श्रद्धायामुदाने निविश्यामृतगुम् हुतम् उदानमन्नेनाप्यायस्व श्रद्धायागुम् समाने निविश्यामृतगुम् हुतम् समानमन्नेनाप्यायस्व अङ्गुष्ठमात्रः पुरुषोऽङ्गुष्ठम् च समाश्रितः ईशः सर्वस्य जगतः प्रभुः प्रीणाति विश्वभुक् वाङ्म आसन् न सोः प्राणः अक्ष्योश्चक्षुः कर्णयोः श्रोत्रम् बाहुवोर्बलम् ऊर्वोरोजः अरिष्टा विश्वान्यङ्गानि तनोः तनुवामे सह नमस्ते अस्तु माहि गुंसीः वयस्सु पन्ना उपसेतुरिन्द्रम् प्रियमेधा ऋषयो नाथमानाः अपध्वान्तमोर्णुहि पूर्धिचक्षुर्मुमुग्ध्यस्मान्निधयेव बद्धान् प्राणानाम् ग्रन्थिरसि रुद्रो माविशान्तकः तेनान्नेनाप्यायस्व नमो रुद्राय विष्णवे मृत्युर्मे पाहि त्वमग्नेद्युभिस्त्वमाशुषुक्षणिस्त्वमभ्यस्त्वमश्मनस्परि
त्वम् वनेभ्यस्त्वमोषधेभ्यस्त्वम् तृणान् नृपते जायसे शुचिः शिवेन मे सन्तिष्ठस्व स्योनेन मे सन्तिष्ठस्व सुभूतेन मे सन्तिष्ठस्व ब्रह्मवर्चसेन मे सन्तिष्ठस्व यज्ञस्यर्थिमनुसन्तिष्ठस्वोपते यज्ञ नम उपते नमः सत्यम् परम् परगुम् सत्येन न सुवर्गाल्लोकाच्यवन्ते कदाचन सतागुम् हि सत्यम् तस्मात् सत्ये रमन्ते तप इति तपो नानशनात्वरं यद्धि परम् तपस्तद्दुर्धर्षम् तद्दुराधर्षम् तस्मात् तपसि रमन्ते दम इति नियतम् ब्रह्मचारिणस्तस्मात् दमे रमन्ते शम इत्यरण्ये मुनयस्तस्मात् शम इत्यरण्ये मुनयस्तस्मात् क्षमे रमन्ते दानमिति सर्वाणि भूतानि प्रशगुंसन्ति दानान्नाति दुश्चरन्तस्मात् दाने रमन्ते धर्म इति धर्मेण सर्वमिदम् परिगृहीतम् नाति दुष्करन्तस्मात् धर्मे रमन्ते प्रजन इति भूयागुंसस्तस्मात् भूयिष्ठाः प्रजायन्ते तस्मात् भूयिष्ठाः प्रजनने रमन्ते ग्रज इत्याह तस्मादग्नज आधातव्या अग्निहोत्रमित्याह तस्मादग्निहोत्रे रमन्ते यज्ञ इति यज्ञोऽखिदेवास्तस्मात् रमन्ते मानसमिति विद्वागुंसस्तस्मात् विद्वागुंस एव मानसे रमन्ते न्यास इति ब्रह्मा ब्रह्मा हि परः परो हि ब्रह्मादानि वा एतान्यपराणि परागुंसि न्यास एवाच्यरे च यद्य एवं वेदेत्युपनिषत् प्राजापत्यो हारुणिः सुपर्णेजः प्रजापतिम् पितरमुपससार किम् भगवन्तः परमम् वदन्तीति तस्मै प्रोवाच सत्येन वायुरावाति सत्येनादित्यो रोचते दिवि सत्यम् वाचः प्रतिष्ठा सत्ये सर्वम् प्रतिष्ठितम् तस्मात् सत्यम् परमम् वदन्ति तपसा देवतामग्र आयन्तपसर्षयः सुवरन्वविन्दन् तपसा सपत्नान् प्रणुदामाराधीस्तपसि सर्वम् प्रतिष्ठितम् तस्मात् तपः परमम् वदन्ति तमेन दान्ताः किल्बिषमवधून्वन्ति तमेन ब्रह्मचारिणः सुवरगच्छन्दमो भूतानान्दुराधर्षन्दमे सर्वम् प्रतिष्ठितम् तस्मात्तमः परमम् वदन्ति शमेन शान्ताः शिवमाचरन्ति शमेन नाकम् चमो भूतानान्दुराधर्षम् च मे सर्वम् प्रतिष्ठितम् तस्माच्छमः परमम् वदन्ति दानै यज्ञानाम् वरोधम् दक्षिणालोके दातारगुम् सर्वभूतान्युपजीवन्ति दानेनाराधीरपानुदन्तदानेन द्विषन्तो मित्रा भवन्ति दाने सर्वम् प्रतिष्ठितम् दानम् परमम् वदन्ति धर्मो विश्वस्य जगतः प्रतिष्ठा लोके धर्मिष्ठम् प्रजा उपसर्पन्ति धर्मेण पापमपनुदति धर्मे सर्वम् प्रतिष्ठितम् तस्मात् धर्मम् परमम् वदन्ति प्रजननम् वै प्रतिष्ठा लोके साधु प्रजायास्तन्तुम् तन्मानः पितृणामदृढो भवति तदेव तस्या अदृढम् तस्मात् प्रजननम् परमम् वदन्त्यग्नयो वै त्रयी विद्या देवयानः पन्थागारः पत्यर्पृथिवीरथन्तरमन्वाहार्जपचनै यजुरन्तरिक्षम् वामदेव्यमाहवनीजः सामसुवर्गो लोको बृहत्
तस्मादग्नीन् परमं वदन्त्यग्निहोत्रगं सायं प्रातर्गृहाणान्निष्कृतिस्विष्टगं सुहुतं यज्ञक्रतूनां प्रायणगं सुवर्गस्य लोकस्य ज्योतिस्तस्मादग्निहोत्रं परमं वदन्ति यज्ञ इति यज्ञेन हि देवादिवङ्गता यज्ञेनासुरा न पानुदन्त यज्ञेन द्विषन्त मित्रा भवन्ति यज्ञे सर्वं प्रतिष्ठितं तस्माद्यज्ञं परमं वदन्ति मानसं वै प्राजापत्यं पवित्रं मानसेन मनसा साधु पश्यति मानसा ऋषयः प्रजा असृजन्त मानसे सर्वं प्रतिष्ठितं तस्मान्मानसं परमं वदन्ति न्यास इत्याहुर्मनीषिणो ब्रह्माणं ब्रह्मा विश्वः कतमस्वयम्भुः प्रजापतिः संवत्सर इति संवत्सरोऽसावादित्यो य एष आदित्ये पुरुषः स परमेष्ठी ब्रह्मात्मायाभिरादित्यस्तपतिरश्मिभिस्ताभिः पर्जन्यो वर्षति पर्जन्येनौषधि वनस्पतयः प्रजायन्त ओषधि वनस्पतिभिरन्नं भवत्यन्नेन प्राणाः प्राणैर्बलं बलेन तपस्तपसा श्रद्धा श्रद्धया मेधा मेधया मनीषा मनीषया मनो मनसा शान्तिः शान्त्या चित्तेन स्मृतिग्स्मृत्या स्मारग्स्मारेण विज्ञानं विज्ञानेनात्मानं वेदयति तस्मादन्नन्ददन् सर्वाण्येतानि ददात्यन्नात् प्राणा भवन्ति भूतानां प्राणैर्मनो मनसश्च विज्ञानं विज्ञानादानन्दो ब्रह्मजो निःस्ववा पुरुषः पञ्चथा पञ्चात्मा येन सर्वमिदं प्रोतं पृथिवी चान्तरिक्षं च द्यौश्च दिशश्च दिशाश्च स वै सर्वमिदं जगत्स स भूतगुं स भव्यं जिज्ञास क्लुप्तरतजारजिष्ठा श्रद्धा सत्यो महस्वान्तमसोपरिष्टा ज्ञात्वा तमेवं मनसा हृदा च भूयो न मृत्युमुपयाहि विद्वान् तस्मान्न्यासवेशान्तपसामतिरिक्तमाहुर्वसुरण्डो विभोरसि प्राणे त्वमसि सन्धाता त्वमसि विश्वधृत्तेजोदास्त्वमस्यग्निरसि वर्चोदास्त्वमसि सूर्यस्य द्युम्रोदास्त्वमसि चन्द्रमस मगृहीतोऽसि ब्रह्मणे त्वामहस ओमित्यात्मानं युञ्जीतैतत्त्वयि महोपनिषदं देवानां गुह्यं य एवं वेद ब्रह्मणो महिमानमाप्नोति तस्मात् ब्रह्मणो महिमानमित्युपनिषत् तस्यैवं विदुषो यज्ञस्यात्मा यजमानः श्रद्धापत्ति शरीरमिध्वरो वेदर्लोमानि बर्हिर्वेदः शिखाहृदयं योपः काम आज्यं मन्यः पशुस्तपोऽग्निर्दमः शमयिता दक्षिणा वाग्घोता प्राण उद्गाता चक्षुरद्वैर्मनो ब्रह्मा श्रोत्रमग्नेद्यावध्रियते क्षायदश्नाति तद्धविर्यत्पिबति तदस्य सोमपानं यद्रमते तदुपसदो यत्सञ्चरत्युपविशत्युत्तिष्ठते च स प्रवर्यो यन्मुखं तदाहवनीयो याव्याहृतिराहुतिर्यदस्य विज्ञानं तज्जुहोति यत्सायं प्रातरत्ति तत्समिदं यत्प्रातर्मध्यं दिनगुं सायं च तानि सवनानि ये अहोरात्रे ते दर्शपूर्णमासो ये अर्धमासाश्च मासाश्च ते चातुर्मास्यानि यर्तवस्ते पशुबन्धाये संवत्सराश्च परिवत्सराश्च ते हर्गणाः सर्ववेदसं वा एतत्सत्रय्यन्मरणं तदववृथ एतद्वैजरामय्यमग्निहोत्रगं सत्रय्य एवं विद्वानुदगजने प्रमीयते देवानामे
तृणामेव महिमानं गत्वादित्यस्य सायुज्यं गच्छत्यथ यो दक्षिणे प्रमीयते पितॄणामेव महिमानं गत्वा चन्द्रमसः सायुज्यगुं स लोकतामाप्नोत्येतौ वै सूर्या चन्द्रमसोर्महिमानौ ब्राह्मणो विद्वानभिजयति तस्मात् ब्रह्मणो महिमानमाप्नोति तस्मात् ब्रह्मणो महिमानम् सहनाववतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ